अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभा माधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने वंशिने ते कृष्णगोविन्द हे रामनारायण श्रीपते श्रीनिधे अच्युतानन्त हे माधवाधोक्षजा द्वारका नायका द्रौपदी रक्षका राक्षसक्षोभितसीतया शोभितो दण्डकारण्यभूपुण्यताकारणः लक्ष्मणेनान्वितो वानरैः सेवितो अगस्त्यसंपूजितो राघवः पातु धेनुकारिष्टकोनिष्टकृद्वेषिणां केशिहाकं सहृद्वंशिकावादकः पूतनाकोपकसुरजाखेलनो बालगोपालकः पातु मां सर्वदा विद्युदुद्योतवान् प्रस्फुरद्वासनं प्रावृढं बोधवत् प्रोल्लसद्विग्रहं वन्ययामालया शोभितोरस्थलं लोहिताङ्घ्रिध्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलैर्भ्राजमानाननं रत्नमौलिम्लसत्कुण्डलं गण्डयोः हारकेयूरकं कङ्कणप्रज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमता प्रत्यहं पुरुषस्पृहं वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरिर्जायते सत्वरं तस्य वस्यो हरेर्जायते सत्वरम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं कृष्णदा